ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। तत्र वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य समासाश्रयविधिप्रकरणे वयं भवामः। अस्य प्रकरणस्य सप्तमः पाठः प्रवृत्तः गतपाठः। तस्मिन् पाठे अस्माभिः एकहलादौ पूरयितव्येन्यतरस्याम् इति सूत्रं पठितम्। तत्र असंयुक्तहलादौ पूरयितव्यवाचके उत्तरपदे परे उदकस्य उद इत्यादेशः स्यात् इति सूत्रार्थः ज्ञातः। उदकुम्भः उदककुम्भः इति उदाहरणं विकल्पेन दृष्टम्। ततश्च प्रत्युदाहरणम् उदकस्थाली इति दृष्टम्। अन्यच्च प्रत्युदाहरणं तत्र उदकपर्वतः इत्यपि दृष्टम्। ततः परम् अस्माभिः सूत्रं पठितं मन्थौदनसक्तुबिन्दुवज्रभारहारवीवधगाहेषु च इति। अस्य च उदमन्थः उदकमन्थः उदौदनः उदकौदनः इत्यादीनि उदाहरणानि क्रमशः साधितानि। ततः परम् इको ह्रस्वो ङोगालवस्य इति सूत्रं पठितम्। इगन्तस्य अङ्यन्तस्य ह्रस्वः वा स्यात् उत्तरपदे इति तस्य अर्थः ज्ञातः। ततः ग्रामणीपुत्रः ग्रामणीपुत्रः इति उदाहरणं विकल्पेन दृष्टं, नाम ह्रस्वविकल्पयुक्तम् उदाहरणं दृष्टं। ततः प्रत्युदाहरणं रमापतिः इति, अन्यच्च प्रत्युदाहरणं गौरीपतिः इति दृष्टम्। गालवग्रहणम् अत्र पूजार्थं वर्तते इति तत्र कश्चन विचारः पठितः। यतः विकल्पः एव साधनीयः यदि, तर्हि सः विकल्पस्तु अन्यतरस्याम् इति अनुवर्तनेनपि सिद्ध्यति। अतः प्राक्तनस्य आचार्यस्य तत्र सम्माननपूर्वकं स्मरणार्थम् अत्र तन्नाम पाठः कृतः, तस्य नाम्नः पाठः कृतः इति। ततः परम् अस्माभिः वार्तिकस्य किञ्चित् पदच्छेदः एव आरब्धः आसीत्। तत् पदच्छेदं दृष्ट्वा अद्य वयम् अग्रे गच्छामः। तद्वार्तिकम् अद्य अस्माभिः पठनीयं वर्तते। एवञ्च समासाश्रयविधिप्रकरणस्य एषः अष्टमः पाठः भवत्यारब्धः। अस्मिन् अष्टमे पाठे तदेव इदं वार्तिकम् इयं वङ् भाविनामव्ययानां चनेति वाच्यम् इति वार्तिकं पठ्यते। तर्हि कृतं पदच्छेदं सकृत् इतोपि संस्मृत्य वयम् अग्रे गच्छामः। तत्र इयुङ् भाविनाम् इति तत्र षष्ठीविभक्तेः बहुवचनं वर्तते। अव्ययानाम् इति षष्ठ्यन्तम् एव वर्तते। च इति अव्ययं, न इति अव्ययम्, इति अव्ययं, वाच्यम् इति प्रथमान्तम् इति। एवं किल। तत्र इयङु अर्हन्ति इति इयङुवङ् भाविनः अत्र णिनि प्रत्ययान्तमिदं पदं भवति। तच्च कथं सिद्ध्यति इति वयं कृदन्तेषु द्रक्ष्यामः। एवं किल। अतः
तत्र व्याख्याता कथयति पश्यन्तु। तदर्हाणाम् इत्यर्थः नाम इयङम् अर्हन्ति ये अथवा उवङम् अर्हन्ति ये। इयङादेशः अस्माभिः पठितः वर्तते, नायम् आदेशः अस्मभ्यं नूतनः, उवङादेशोऽपि अस्माभिः पूर्वं पठितः वर्तते। अचिष्णुधातुभ्रुवाङ् योर्यङुवङौ इत्यादिषु अस्माभिः शब्दाधिकारे विस्तरेण अनयोः द्वयोः आदेशयोः विषये पठितं वर्तते। अस्तु, तर्हि नाम तादृशानि अव्ययानि, अव्ययानाम् इत्यपि प्रयुक्तं खलु। अव्ययानाम् इत्येतस्य पदस्य विशेषणपदं भवति किम्? इयङुवङ् भाविनाम् इति। तर्हि नाम इयङादेशः यस्य अव्ययस्य कस्याञ्चित् अवस्थायां क्वचित् भवितुम् अर्हति। प्रकृते एव इयङादेशः अपेक्षितः इति नास्ति, प्रकृते एव च उवङादेशः अपेक्षितः इत्यपि नास्ति, परन्तु कस्याञ्चित् अवस्थायां क्वचित् प्रक्रियायां तादृशं किमपि अव्ययं वर्तते यस्य अव्ययस्य इयङादेशः भवितुम् अर्हति इति खलु। तेषामपि तत्र विकल्पेन नैव, विकल्पः तु अत्र नोच्यते। अस्तु, पश्यामः, विकल्पः अस्ति वा न वा अग्रे ज्ञास्यति। तेषां न भवति, निषेधः क्रियमाणः वर्तते। किं न भवति? यत् सूत्रेण उक्तं तन्न भवति इति। नैव नैव, तथा नास्ति। अव्ययानाम् इत्यस्य विशेषणं नास्ति इयङुवङानाम् इति। अवधानं कुर्वन्तु, मया असङ्गतं व्याख्यातं, सङ्गतम् एवं पश्यन्तु। तत्र चकारग्रहणम् अस्ति खलु वार्तिके, अतः विषयद्वयम् अत्र अस्ति। इयङुवङ् भाविनां नाम ये इयङुवङ् भाविनः सन्ति तेषां, नाम तादृशाः शब्दाः येषां शब्दानाम् इयङादेशः क्वचित् भवितुम् अर्हति। एवमेव तादृशानि इयङुवङ् इयङ् आदेशः उवङादेशः येषां शब्दानां भवितुम् अर्हति तादृशाः शब्दाः, किञ्च अव्ययानि। पृथक् पृथक् पदद्वयं वर्तते, विशेष्यविशेषणभावः अत्र नास्ति। अतः तत्र किञ्चित् पूर्वं मया उक्तस्य परिष्कारः कर्तव्यः। तत् परिष्कृत्य अवगच्छन्तु अधुना वार्तिकम्। एवं तादृशाः शब्दाः येषां शब्दानाम् इयङादेशः उवङादेशः च क्वचित् भवितुम् अर्हति। अत्रैव भवेत् इति नास्ति, अन्यत्र अत्र च न भवति, परन्तु क्वचित् कस्याञ्चित् अवस्थायां तेषाम् इयङादेशाय अर्हता भवति, एवं खलु। अपि च अव्ययानि यानि वर्तन्ते तेषाम् अव्ययानां च न भवति। किन्न भवति? इको ह्रस्वोऽङ्योगालवस्य इत्यनेन सूत्रेण यदुच्यते तन्न भवति। तेन किमुच्यते? इगन्तस्य अङ्यन्तस्य ह्रस्वः वा भवतु इत्युच्यते। तेन ह्रस्वः इत्युच्यते। अतः तद्विषये इदानीम् अस्माभिः द्रष्टव्यं वर्तते। तर्हि इदानीम् इयङुवङ् भाविनाम् उदाहरणानि स्वीकरिष्यन्ते। ततः परम् अव्ययानाम् एकम् उदाहरणं स्वीकरिष्यते। वयं इको ह्रस्वोऽङ्योगालवस्य इत्यस्य वार्तिकस्य निषेधं पठन्तः स्मः इति बुद्धौ स्थापनीयं। तन्न इति सूत्रस्य, कस्य इको ह्रस्वोऽङ्योगालवस्य इत्यस्य सूत्रस्य निषेधं वार्तिकेन पठन्तः स्मः इयङुवङ् भाविनामव्ययानां च नेति वाच्यम् इति बुद्धौ संस्थाप्य एव अग्रिमानि उदाहरणानि साधनीयानि। अस्तु, किमस्ति उदाहरणमस्ति श्रीमदः इति। अपरञ्च भ्रूभङ्गः इति एतद् उदाहरणद्वयम् इयङुवङ् भाविनां शब्दानां ह्रस्वस्य निषेधविधानस्य उदाहरणं वर्तते।
एवं खलु। तत्र कथयति व्याख्यातारं पश्यन्तु। श्रीभ्रूशब्दौ अजादिप्रत्यये परे इयङु अङौ इयङु अङर्हौ भवति। इयङु अङर्हौ इति भावः। यदा अच् प्रत्ययः परतः भवति, कस्मात्? श्रीशब्दात्। भ्रू इत्यस्मात् शब्दात् च परतः यदा अच् प्रत्ययः भवति, तदा अनयोः तत्र इयङादेशः उमङादेशश्च क्रमशः भवति खलु। अतः एव श्री इति शब्दस्य तत्र द्विवचने अथवा बहुवचने किं रूपं भवति? शब्दाधिकारे पठितमासीत् खलु। इति चेत् श्रियौ श्रियः। यतः औ इति अचि अन्तर्भवति, अतः तस्मिन् परतः इयङादेशो भवति। एवमेव भ्रू इत्यत्रापि भ्रू इत्यस्मात् परतः अजादिप्रत्ययः यदा भवति, तदा तस्य स्थाने अपि तत्र उमङादेशो भवति। अतः तत्र भ्रूः भ्रुवौ भ्रुवः एवं रीत्या रूपाणि भवन्ति खलु। तानि अस्माभिः पठितानि एव वर्तन्ते शब्दाधिकारे, अतः अयं विषयः नूतनः नास्ति। तर्हि श्रीशब्दः भ्रूशब्दश्च इयङादेशम् उमङादेशं च प्राप्नोति यदा अजादिप्रत्ययः परतः भवति। कथम् अजादिप्रत्ययस्य परिगणनम् इति चेत् अचिष्णुधातु अचि इति पठितं खलु तस्मिन् सूत्रे। अचिष्णुधातु भ्रुवाङ् योरिवङु इति पठितं खलु। अतः तथा एवं किल। उदाहरणं तु वर्तते श्रीमदः। तच्च उदाहरणं कथं साधनीयं, तस्य विग्रहः कथं कर्तव्यः इति चेत् श्रियः मदः श्रीमदः इति भवति। तत्र श्रीः अर्थात् लक्ष्मीः, तस्याः मदः। मदः नाम तदेव गर्वविशेषः इति। नाम मम सविधे तावती श्रीः वर्तते, अथवा तावती श्रीः वर्तते। तावत् अभिमानं प्रकटय्य यः मदे एव विचरति, तस्य यस्य मदः जातः भवति, अतः तदवस्थायां कथयामः वयम् अस्य तु श्रीमदः जातः वर्तते। अतः अथवा मदी हर्षे अपि धातुः श्रूयते। श्रियः हर्षः इत्यपि अर्थान्तरं भवितुम् अर्हति। प्रसङ्गानुरोधेन अर्थः ग्राह्यः। तर्हि श्रीमदः, तर्हि अत्र श्रीमदः इत्यवस्थायां तत्र श्रियः मदः इति कः समासः कृतः? षष्ठीसमासः कृतः। षष्ठीतत्पुरुषसमासः अत्र ज्ञातव्यः। प्रातिपदिकसंज्ञा सुब्लुक्। लौकिकालौकिकौ विग्रहौ तु भवतां स्पष्टौ इति भावयामि। किम् अवशिष्यते? श्रीमद इति अवशिष्यते। श्रीमद इत्यवस्थायाम् इदानीम् इको ह्रस्वो ञोगालवस्य इत्यनेन सूत्रेण तत्र शी इत्यस्य यः ईकारः वर्तते, तस्य ईकारस्य ह्रस्वः प्राप्तः भवति। एवं खलु। परन्तु सः ह्रस्वः अत्र नापेक्षितः। तत्र शी इति शब्दः अपि अङ्यन्तः एव। यथा लक्ष्मी इति शब्दः अङ्यन्तः भवति, तद्वत् श्री इति शब्दोऽपि अङ्यन्तः भवति। तद्विषये अस्माभिः पूर्वं पठितमासीत् किल। तत्र शि इति धातोः औणादिके क्विपि परतः दीर्घादिकं विधाय शी इति लभ्यते। तत्र ञः ईकारः सः नास्ति इति कृत्वा एव तत्र इको ह्रस्वो ञोगालवस्य इत्यनेन सूत्रेण तत्र ह्रस्वः प्राप्तः भवति। परन्तु ह्रस्वयुक्तः प्रयोगः अत्र नापेक्षितः। अतः इयङ्वङ् भाविनाम् इत्यनेन इयङ्वङ् भाविनः सन्ति ये शब्दाः, तेषां शब्दानाम् अत्र तत्र नाम ह्रस्वः न भवति इति निषेधः उच्यते। अतः श्रीमद सु ऋत्वविसर्गे सति श्रीमदः इत्येव प्रयोगः तत्र भवति इत्यर्थः। समीचीनं। भ्रूभङ्गः इति खलु उच्यते। तत्र
भ्रुवः भङ्गः एवं विग्रहः भवति कर्तव्यः। भ्रूङ्स् भङ्गसु इति अलौकिकविग्रहः। षष्ठी समासः प्रातिपदिकसंज्ञा सुब्लुक्। अत्रापि अङ्यन्तत्वात् भ्रू इत्यस्य अङ्यन्तत्वात् नाम ङन्तम् अस्य नास्ति इति कृत्वा इको ह्रस्वो ञोगालवस्य इत्यनेन सूत्रेण ह्रस्वविधानं प्राप्तं विकल्पेन, परन्तु वार्तिकद्वारा निषिध्यते सर्वथा। अतः अत्र भ्रुभङ्गः इति अनिष्टः प्रयोगः अन्यथा भवति स्म, परन्तु प्रयोगः अपेक्षितः भ्रूभङ्गः इति दीर्घ ऊकारयुक्त एव प्रयोगः अपेक्षितः। अतः भ्रूभङ्गः इति सिद्ध्यति। समीचीनम्। भ्रूभङ्ग इति शब्दात् सुप्रत्यये सति भ्रूभङ्गः इत्यस्य सिद्धिर्जायते इत्यर्थः। इति तु यङ्वङ् भाविनाम् अस्माभिः उदाहरणद्वयं दृष्टम्। इदानीम् अन्यः अपि विषयः यः वार्तिके उक्तः वर्तते पृथक्तया, तं विषयं पुरस्कृत्यापि वयं प्रवर्तामहे। कः विषयः उक्तः? अव्ययानां न इत्युक्तं। तत्र तस्य उदाहरणं दीयते शुक्लीभावः इति। तत्र शुक्लः सम्पद्यते इति विग्रहः कश्चन भवति। तत्र अभूततद्भावार्थे च्विप् प्रत्ययः भवति। सूत्रं भवति गृह्वस्ति सम्पद्यकर्तरि च्विः, गृह्वस्ति सम्पद्यकर्तरि च्विः इति एकं सूत्रं पठिष्यते अस्माभिः अग्रे। अभूततद्भावार्थे तद्भवति। अभूततद्भावार्थः अपि कः भवति इति सामान्येन चर्चा अस्माकं पूर्वं प्रसङ्गेषु प्रवृत्ता वर्तते, परन्तु विशेषेण तु अस्माभिः अग्रे एव पठिष्यते। किञ्चित् स्मारणपूर्वकम् अत्रापि वक्ष्यते। व्याख्याता किं कथयति पश्यन्तु। शुक्लिभाव इति अभूततद्भावे च्विप् प्रत्यये अस्य च्वौ इति ईत्वम्, एवं खलु। च्वौ इति दीर्घः, ऊर्याचुडाचश्च इति निपातत्वात् अव्ययत्वम् इति भावः। अस्तु, पश्चात् वक्ष्यते। आदौ वयं प्रक्रियाशः गच्छामः। तर्हि शुक्लीभावः, शुक्लः सम्पद्यते इति खलु विग्रहः। तर्हि तत्र शुक्लशब्दात् सुप्रत्ययः, ततः अग्रे तत्र सम्पद्यते इत्यस्मिन् अर्थे भाव इति शब्दः अपि स्वीक्रियते। भू इति शब्दात् तत्र घञ् इति प्रत्यये सति भू धातोः वृद्धिः भवति। भू भ आव भाव इति प्रयोगः सिद्धः भवति। अतः का स्थितिः जायते? शुक्ल च्वी भाव। च्वी इति यः वर्तते अत्र, तस्य सर्वलोपः भवति, सः न तिष्ठति। परन्तु तस्मिन् च्वी प्रत्यये परतः आदौ तत्र शुक्लशब्दः यः विहितः अस्माभिः, शुक्लसु इति विग्रहे स्वीकृतमासीत् खलु। शुक्लसु इत्यवस्थायां तत्र प्रातिपदिकसंज्ञत्वात् लुक् भवति, सु इत्यस्य लुक् भवति। तर्हि शुक्लच्वी भाव इति इत्यवस्थायां तत्र अस्य चौ व्याख्यातारं पश्यन्तु। अभूततद्भावे च्वि प्रत्यये अस्य चौ इति ईत्वं। समीचीनं। च्वि प्रत्यये परतः अस्य नाम अकारस्य इत्यर्थः। तत्र शुक्ल इत्यत्र यः लकारोत्तरवर्ती अकारः वर्तते, तस्य अकारस्य स्थाने ईकारः भवति इत्यर्थः। अतः शुक्ली च्वी भाव, तत्र च्वी इत्यस्य तु लोपः भवति, तत्र इकारस्य लोपः भवति, चकारस्य अपि लोपः भवति इति संज्ञत्वात्। अवशिष्टः व इति तस्य वेरप्रृक्तस्य इत्यनेन सूत्रेण लोपः एव भवति। अतः किमपि न अवशिष्यते। अतः शुक्लीभाव इति आहत्य लभ्यते। इदानीम् अत्र शुक्ली इति अस्ति खलु, शुक्लीभाव इत्यस्मिन् पदे शुक्ली इति अस्ति खलु, तस्मात् परतः भाव इति उत्तरपदं वर्तते एव। शुक्ली इत्यस्य पूर्वपदत्वम् अत्र वर्तते। अतः अत्र
इको ह्रस्वो ञोगालवस्य इत्यनेन सूत्रेण शुक्ली इत्यत्र विद्यमानः वर्तते यः इक् ई यः च्विप्रत्यये परतः दीर्घ ईत्वद्वारा लब्धः वर्तते। अतः तस्य ईकारस्यापि ह्रस्वः स्यात्। ह्रस्वः यदि स्यात् तर्हि शुक्लिभावः इति प्रयोगः अनिष्टः स्यात्, परन्तु सः प्रयोगः नापेक्षितः इति कृत्वा तत्र वार्तिकेन उच्यते अव्ययानाञ्चन इयं भाविनाम् अव्ययानाञ्चन। अतः अत्र यानि नाम शुक्लीभावः इत्यत्र शुक्ली इत्यस्य अव्ययत्वं भवति। अव्ययत्वं कथं भवति इति व्याख्याता स्मारयन् अस्ति, पश्यन्तु। नाम ऊर्यादिचुडाचश्च इति निपातत्वात् अव्ययत्वम् इति भावः। नाम च्विप्रत्ययान्ताः निपात्यन्ते क्व ऊर्यादिच्विडाचश्च। ऊर्यादिचुडाचश्च इति च सूत्रम् अस्माभिः पूर्वं पठितं वर्तते। अतः च्विप्रत्ययान्तानां तत्र निपातत्वं भवति, निपातानाञ्च स्वरादिनिपातम् अव्ययम् इत्यनेन अव्ययत्वं भवति। अतः अव्ययत्वम् अत्र शुक्ली इत्यस्य भवति। शुक्ली इत्यस्य अव्ययत्वे सति तत्र किमिति चेत् तत्र प्राप्तः यः ह्रस्वः सः ह्रस्वः निषिध्यते इत्यर्थः। अतः तत्र अतः शुक्ली नाम तत्र ह्रस्वः न भवति, दीर्घः एव तिष्ठति, शुक्लीभावः इति प्रयोगः सिद्ध्यति। व्याख्याता तत्र किं कथयन् अस्ति, अभूततद्भावे च्वी प्रत्यये अस्य च्वौ इति ईत्वम् अस्तु, नाम दीर्घः ईकारः विधीयते। तर्हि कथयति अग्रे च्वौ इति दीर्घः, नाम च्वौ इत्यनेन नाम च्वौ प्रत्यये परतः दीर्घः। ईकारस्तु तत्र दीर्घः एव खलु भवति। अतः च्वौ इति सूत्रस्य वक्तव्यस्य अपेक्षा का वा न वा? तत्र ईत्वं जायते एव खलु अकारस्य स्थाने। सत्यम्, अकारस्य स्थाने अस्य च्वौ इत्यनेन ह्रस्वः इकारः आदिश्यते वा अथवा सामान्येन ईत्वम् आदिश्यते वा तद् द्रष्टव्यम् अस्ति। अस्य च्वौ किं वदति सूत्रम्, ई इति वर्तते। अचवर्णान्तस्य अङ्गस्य च्वौ परतः ईकारादेशो भवति, दीर्घः ई इत्येव आगच्छति खलु। अतः तत्र शुक्ली भवति, शुक्ली स्यात्, खट्वी करोति, खट्वी स्यात् इत्यादीनि उदाहरणानि साध्यन्ते खलु। अत्र च ईघ्रात्मोः इत्यस्मात् सूत्रात् ई इति अनुवर्तते, स च दीर्घः एव वर्तते। तर्हि च्वौ इत्यनेन दीर्घकथनस्य किं प्रयोजनं? च्वौ च इत्यनेन सूत्रेण पुनः ईकारः दीर्घः एव अस्ति, पुनः तस्य दीर्घस्य पुनः दीर्घविधाने च्वौ च इति वचनस्य प्रयोजनं किम् इति चेत् भवतु तद् यत्र तत्सूत्रमस्माभिः क्व पठनीयमस्ति। वस्तुतः अस्मिन् विषये वयं तद्धितप्रकरणे स्वार्थिकप्रकरणे विस्तरेण पठिष्यामः। तत्र स्वार्थिकप्रकरणे एव एते सर्वेपि विषयाः अस्माभिः पठिष्यन्ते। गृहस्थयोगे सम्पद्यकर्तृच्विः, अपि च किमिति अस्य च्वौ, च्वौ च, क्यच्योश्च, च्वौ च इत्यादीनि सूत्राणि। वस्तुतः सम्यगेव अत्र उक्तं व्याख्यात्रा। नाम पश्यन्तु भवन्तः किमुक्तवान् सः, अस्य च्वौ इति ईत्वं, च्वौ च इति दीर्घः। अस्य च्वौ इत्यनेन ईत्वमेव विधीयते, नास्ति तत्र संशयः। परन्तु तत्र क्वचित् अस्य च्वौ इत्यस्य प्रवृत्तिः न भवति, यथा प्रयोगाः केचन वर्तन्ते। कथं? तत्र शुचि भवति, तत्र इकारान्तस्य अपि दीर्घः अपेक्षितः।
च्वि प्रत्यये परतः। शुचि इत्यत्र तु ह्रस्वः इकारः भवति, तस्य अकारान्तता न भवति। यथा अत्र शुक्ल इत्यस्य शब्दस्य तु अकारान्तता भवति, अतः तत्र तु अस्य चौ इत्यनेन ईत्वं विधीयते, अपेक्षितं रूपं लभ्यते, क्लेशो नास्ति। परन्तु तत्र नाम शुचि भवति इत्यादिषु तत्र अकारः नास्ति, शुचि इति शब्दः अकारान्तः नास्ति, अतः तत्रापि तत्र विद्यमानस्य इकारस्य एव दीर्घः भवतु, तदर्थं तत्र नाम आम्, तर्हि तत्र शुचि इत्येतेषु प्रयोगेषु तु अकारान्तता नास्ति, अतः तत्र विद्यमानस्य इ वर्णस्य एव दीर्घः भवतु, तदर्थं चौ च इति सूत्रम् आरभ्यते। तत्सर्वं तद्धितप्रकरणे स्पष्टता भविष्यति। अतः शुचि भवतु इत्यादिषु प्रयोगेषु तत्र इकारस्य दीर्घः स्यात् इति एतदर्थं चौ इति यत् सूत्रं, चौ च इति सूत्रं यद् उक्तं तद् अत्र न्याय्यत्वात् प्राप्तं भवति। यद्यपि सत्यम् ईकारः एव अत्र वर्तते, क्व शुक्ली भवति इत्यत्र अस्य चौ इत्यनेन ईत्वमेव विहितं, परन्तु न्याय्यत्वात् पुनः चौ इत्यनेन तत्र दीर्घत्वस्य प्राप्तिः वर्तते। अतः पर्जन्यवल्लक्षणप्रवृत्तिरेव एषा। यद्यपि अत्र पूर्वमेव दीर्घम् अस्ति, दीर्घस्य दीर्घविधानेन किं, परन्तु पर्जन्यवल्लक्षणप्रवृत्त्या तस्य प्राप्तिः वर्तते। चारितार्थ्यं तु चौ च एतस्य शुचि भवति इत्यादिषु प्रयोगेषु अस्माभिः तद्धितेषु पठिष्यते। अतः अत्र भवतां श्रोतॄणाम् अथवा अध्येतॄणां कश्चन भ्रमः भवितुम् अर्हति, अस्य चौ इत्यनेन ईत्वं जातं खलु, अतः चौ इत्यनेन तत्र पुनः दीर्घविधानं कुतः कर्तव्यम् इति चेत् तस्य स्पष्टतार्थं किञ्चित् उक्तं। विशेषेण तु अत्र पूर्णतया स्पष्टता तद्धितेषु स्वार्थिकप्रकरणे भविष्यति, अतः तद् अस्माभिः बुद्धौ स्थापनीयम्। अस्तु, भवतु। अव्ययत्वं च साधितं च्विप्रत्ययान्ताः अव्ययत्वं भजन्ते शब्दाः कुतः ऊर्यात् चुडाचश्च इत्यस्मिन् सूत्रे च्विप्रत्ययान्तानां निपातसंज्ञा उक्ता। निपाताः तत्र स्वरादिनिपातमव्ययम् इति अनुशासनद्वारा अव्ययसंज्ञकाः अपि भवन्ति इति अस्माभिः ज्ञायते एव। अतः प्रकृते तत्र ह्रस्वः न भवति इति न सत्यम्, इको ह्रस्वो ञोगालवस्य इत्यनेन ह्रस्वः न भवति, शुक्लीभावः इत्येव भवति, शुक्लिभावः इति न भवति इत्यर्थः इति एतावान् विशेषः एतद्वार्तिकस्थः अस्ति। इदानीम् अस्य निषेधस्य निषेधः अस्माभिः अग्रिमेण वार्तिकेन पठ्यते। नाम अस्य निषेधस्य निषेधः कोऽर्थः नाम सूत्रस्य प्रवृत्तिः अथवा सूत्रेण यदुच्यते तत् प्रवर्तते इत्यर्थः। अतः स च अस्य निषेधस्य निषेधः इत्थं भवति। कथं भवति? अभ्रूकुंसादीनाम् इति वक्तव्यम् इति वार्तिकं। तत्र पदच्छेदः अभ्रूकुंसादीनाम् इति षष्ठीविभक्तेः बहुवचनं भवति। इति अव्ययं भवति। वक्तव्यम् इति प्रथमान्तं भवति। अभ्रूकुंसौ तत्र अभ्रुकुंसः आदौ अस्ति येषां ते अभ्रुकुंसादयः तेषाम् अभ्रुकुंसादीनाम् एवं रीत्या तत्र विग्रहः ज्ञातव्यः। षष्ठ्यन्तं तत्पदं भवति। अस्तु, वार्तिकस्य अर्थं पश्यन्तु। किं कथयति व्याख्याता? भ्रूशब्दस्य उवङ्भावितया ह्रस्वनिषेधः यः प्राप्तः सः न इत्यर्थः। नाम तदेव ह्रस्वनिषेधः केन प्राप्तः? इयङ्वङ्भाविनाम् अव्ययानां च नेति वाच्यं। समीचीनं। तत्र निषेधः कृतः न भ्रूकुंसादीनां। तत्र भ्रूकुंसः आदौ येषां ते भ्रूकुंसादयः इति खलु विग्रहः कृतः। तत्र नया अपि विग्रहः कर्तव्यः। न भ्रूकुंसादीनां
नहि तत्पुरुषः तत्र नै अपि योजनीयः न भ्रूकुंसादीनाम् अभ्रूकुंसादीनां न लोपो नयः इत्यनेन नयः न लोपः जायते एवं किल। अतः तेन अत्र भवति अग्रे निषेधः नाम निषेधस्य निषेधः वक्ष्यते इति। तर्हि वार्तिकार्थः अस्माभिः दृश्यमानः आसीत्। किम् उच्यमानमस्ति? भ्रूशब्दस्य उङ्भावितया ह्रस्वनिषेधः यः प्राप्तः सः न इत्यर्थः एवं खलु। तर्हि अत्र भ्रूकुंसादिषु केवलः भ्रूशब्दः एव ग्राह्यः इत्यस्ति वा? यतः वार्तिकस्य अर्थः कथं क्रियमाणः वर्तते? भ्रूशब्दस्य इति उच्यते, परन्तु मूले किमुक्तं? वार्तिकेन किमुच्यते? अभ्रूकुंसादीनां नाम भ्रूकुंसादयः ये केचन शब्दाः वर्तन्ते तेषु शब्देषु अपि तत्र भ्रू इति शब्दः यः वर्तते तस्य भ्रूशब्दस्य यः ऊकारः वर्तते तस्य स्थाने ह्रस्वस्य निषेधः न स्यात्, अपि तु निषेधः एव स्यात् इति वार्तिकस्य अर्थः। एवं खलु। नाम नाम व्याख्यात्रा यः वार्तिकस्य अर्थः उक्तः तम् अर्थं ज्ञात्वा तु इत्थं भासते यत् अभ्रूकुंसादयः ये केचन शब्दाः वर्तन्ते तेषु शब्देषु तत्र पूर्वपदं भ्रू इत्येव वर्तते। अतः एव तत्र किम् उक्तवान्? भ्रूशब्दस्य उवङ्भावितया ह्रस्वनिषेधो यः प्राप्तः सः न भवति इति। इदानीं वार्तिकानाम् अपि तत्र कश्चन गणः पठ्यते वा क्वचित् इति तु द्रष्टव्यम्। अतः एकवारम् अष्टाध्याय्याम् एतत् स्थलं वयं पश्यामः। नास्ति तथा, नाम एतेषां गणपाठस्तु पाणिनिना एव लिखितः। तत्र वार्तिकस्य गणपाठस्य नाम वार्तिकेन एवं रीत्या तत्र आदिशब्दमादाय शब्दानां यः निर्देशः कृतः तेषां शब्दाः यद्यपि कदाचित् भाष्यादिषु परिगणिताः भवितुम् अर्हन्ति अथवा उदाहरणानि दृष्ट्वा एव तत्र ज्ञातव्यम् अस्माभिः भवति। नाम यथा अत्र उक्तं खलु अभ्रूकुंसादीनां, तर्हि अभ्रूकुंसादयः के शब्दाः इति जिज्ञासा जायते खलु। अतः मया कथ्यते इति चेत् ते प्रयोगवशादेव ज्ञातव्याः। यतः गणपाठः तु वार्तिककारेण न लिखितः, सूत्रकारेण लिखितः, तत्रापि सूत्राणि आदाय लिखितः। अथवा सूत्रेषु पठितः यः गणः तस्य गणपाठे एव क्वचित् अन्तः एते भ्रूकुंसादयः शब्दाः अपि भवितुम् अर्हन्ति। सः अपि एकः विषयः अनुसन्धानस्य अस्ति, द्रष्टव्यः। परन्तु यदि तथा अभविष्यत् तर्हि व्याख्याता नूनमेव लिखति स्म, परन्तु सः न लिखितवान्। अतः पश्यामः इदानीं तत्र भ्रूकुंसादयः ये सन्ति ते अत्र प्रायः सर्वेपि चर्चिताः सन्ति। यः विचारः अधुना अग्रे अस्माभिः आरप्स्यते तस्मिन् विचारे ते भ्रूकुंसादयः शब्दाः चर्चिताः सन्ति। अतः तैः स्पष्टता भविष्यति। सद्यः तु व्याख्याता यथा वदन् वर्तते तथा वयम् अग्रे गच्छामः। किं कथयति? भ्रूशब्दस्य उवङ्भावितया ह्रस्वनिषेधः यः प्राप्तः सः न इत्यर्थः। समीचीनं। नाम ह्रस्वनिषेधः केन प्राप्तः? इयं वङ् भाविनामव्ययानाञ्चनेति वाच्यम् इत्यनेन वार्तिकेन यः ह्रस्वनिषेधः प्राप्तः सः न भवतु। तर्हि ह्रस्वस्य निषेधस्य निषेधः एषः वर्तते। कः? अभ्रूकुंसादीनाम् इति वक्तव्यं। तर्हि ह्रस्वः भवति इत्यर्थः, विकल्पेन च भवति इत्यर्थः। कुतः? यथा सूत्रस्य निषेधः यः आरब्धः तस्यापि निषेधः यदा कृतः तर्हि सूत्रस्य कार्यं तु इदानीं प्रवृत्तिम् अर्हत्येव, तस्य प्रवर्तनं तु अधुना जायते एव। एवं किल। अतः इतः परम् इदानीं सूत्रस्य एव कार्यम् एतद् वार्तिकसहकारेण भविष्यति इत्यर्थः। समीचीनं। तर्हि प्रयोगं पश्यन्तु। प्रयोगद्वयं साधनीयम् अस्माभिः।
भ्रुकुंसः इति ह्रस्वपक्षे, भ्रूकुंसः इति दीर्घपक्षे इति। तत्र बहुव्रीहिः अपि वक्तुं शक्यते। कथं भ्रुवौ कुंसौ यस्य, एवं किल? नैव, भ्रुवौ तत्र कुंसः यस्य इति विग्रहः अपि कर्तुं शक्यते। तत्र भ्रुवौ इति द्विवचनान्तत्वेन पठ्यते, कुंसः इति एकवचनान्तत्वेन पठ्यते। यतः द्वयोः अपि भ्रुवोः तत्र ग्रहणं भवितुम् अर्हति। भ्रूः ज्ञायते किल, नेत्रस्य उपरि तस्य नामान्तरं न भ्रूः इति व्यवह्रियते, नामान्तरं किं स्यात्, कोशः द्रष्टव्यः। हिन्दीभाषायां भौंः इत्युच्यते। नेत्रस्य उपरि तत्र लघु लघु केशाः भवन्ति ये, मध्यभागात् वामभागं प्रति अथवा मध्यभागात् दक्षिणभागं प्रति, सः भागविशेषः भ्रूशब्देन व्यवह्रियते। अतः भ्रुवौ कुंसः यस्य, तत्र कुंसः शब्दः शोभार्थे अपि प्रयुज्यते इति कोशादिषु अस्माभिः द्रष्टुं शक्यते। अन्यः अपि अर्थः भवितुम् अर्हति। अथवा भ्रुवौ कुंसौ यस्य, एवं रीत्यापि विग्रहः सम्भवति। तथा चेत् अत्र अलौकिकविग्रहः कर्तव्यः, भ्रू औ कुंससु, यदि शोभार्थे कुंसशब्दः एकवचने एव स्वीकर्तव्यः तर्हि। ततः प्रातिपदिक आदौ तु समासः, केन, बहुव्रीहिसमासः अनेकमन्यपदार्थे इत्यनेन। ततः प्रातिपदिकसंज्ञा, ततः सुबुलुक् भ्रूकुंस इति अवशिष्यते। भ्रूकुंस इत्यवस्थायां प्रक्रिया कथं? ह्रस्वोऽङो इको ह्रस्वोऽङोगालवस्य इत्यनेन सूत्रेण आदौ अङ्यन्तस्य भ्रू इत्यस्य ह्रस्वः प्राप्तः। परन्तु भ्रू इति शब्दः उवङ्भावी अस्ति खलु, उवङ्भावी अस्ति इति कृत्वा इयङुवङ्भाविनाम् अव्ययानां नेतिवाच्यम् इत्यनेन ह्रस्वनिषेधः प्राप्तः। उवङ्भाविः कथमस्ति, उवङ्भावी अयं शब्दः कथमस्ति भू इति चेत् द्विवचनस्य रूपं पश्यन्तु। प्रथमाविभक्तेः द्विवचनस्य रूपं किम् अस्ति, भ्रुवौ। तत्र भूशब्दात् औ प्रत्ययः क्रियते। ततः अचिष्णुधातु इत्यादि व्यवस्था द्वारा तत्र उवङ् इति आदेशः विधीयते। भृ उव् औ मेलनेन भ्रुवौ इति प्रयोगः भवति सिद्धः। एवं किल? एवं तर्हि उवङ्भावी एषः वर्तते इति कृत्वा इयङुवङ्भाविनाम् इत्यनेन निषेधः प्राप्तः। परन्तु सः निषेधः अपि अत्र नापेक्षितः इति कृत्वा अभ्रूकुंसादीनाम् इति वक्तव्यं। नाम न भ्रूकुंसादीनां, नाम ह्रस्वनिषेधः भ्रूकुंसादीनां न भवति इति कृत्वा अत्र सूत्रस्य कार्यं इदानीं लब्धावकाशं भवति। अतः भ्रू इत्यस्य स्थाने ह्रस्वः उ इति पक्षे भवति, भ्रुकुंसः इति भवति पक्षे च। तत्र सः दीर्घः तथैव तिष्ठति, अतः भ्रूकुंसः इत्यपि प्रयोगः भवति इत्यर्थः। एवं खलु? अग्रिमम् उदाहरणं दीयते, भ्रूकुटिः। भ्रुकुटिः, भ्रूकुटिः, एवं रीत्या अग्रिमम् उदाहरणं वर्तते। तस्य विग्रहः कथं ज्ञातव्यः? भ्रुवः कुटिः, कुटिः अर्थात् तीर्यक्त्वं। किञ्चित् कदाचित् कोपवशात् वा अथवा केनचन अभिनयादिवेलायां वा अथवा सामान्यवार्तालापसन्दर्भे वा तत्र तस्य या भ्रूः भवति तस्यां भ्रुवि तिर्यक्त्वम् उत्पाद्यते अथवा एवम् उपरि उत्थाप्यते। मुखे भङ्गिं तत्र भङ्गिमानम् उत्पाद्य, विशिष्टं भङ्गिमानम् उत्पाद्य नाम अर्थात् मुखाकृतिं तथा कृत्वा तत्र तिर्यक्त्वं भ्रुवि उत्पाद्यते। अतः सा स्थितिः भ्रूकुटिः इत्युच्यते अथवा भ्रुकुटिः इत्युच्यते।
तर्हि तत्र भ्रुवः कुटिः इति विग्रहः क्रियते। तत्र षष्ठीसमासः तु वक्ष्यते। ततः पूर्वम् अलौकिकविग्रहः कथम्? अलौकिके विग्रहे भ्रू ओस् कुटि सु इति स्थितिः भवति। षष्ठी तत्पुरुषसमासो भवति, प्रातिपदिकसंज्ञा सुब्लुक् भ्रू कुटि इति अवशिष्यते। पूर्वदेव अत्रापि प्रक्रिया, नाम इको ह्रस्वोऽङ्योगालवस्य इत्यनेन सूत्रेण ह्रस्वः प्राप्तः भवति अङ्यन्तस्य भ्रू इत्यस्य, परन्तु इयङ्वाङ् भाविनाम् इत्यनेन निषेधः प्राप्तः भवति ह्रस्वस्य। तस्य निषेधस्यापि निषेधः अभ्रूपुंसादीनाम् इत्यनेन क्रियते यदा तदा अत्र ह्रस्वः उवर्णः विकल्पेन लभ्यते एव। अतः भ्रुकुटिः इत्यपि उदाहरणं भवति, भ्रूकुटिः इत्यपि उदाहरणं भवति। ह्रस्वान्तमपि ह्रस्वयुक्तम् उदाहरणमपि, ह्रस्व उकारयुक्तम् उदाहरणमपि, दीर्घोकारयुक्तम् उदाहरणमपि अस्माकं सविधे लब्धं भवति इत्यर्थः। समीचीनम् इति अस्य निषेधस्य उदाहरणद्वयं पठितम्। अत्र सन्ति केचन विचाराः इतोपि। किं कथयति अग्रे व्याख्याता तत् पश्यन्तु। अकारो नेनेति, अर्थात् मूले किमपि उक्तं तत् पश्यन्तु। मूले किमुक्तम्? अकारः अनेन विधीयते इति व्याख्यान्तरं। नाम केचन एवमपि अत्र अन्यां व्याख्यां कुर्वन्ति इति, नाम एतेन नाम अयं निषेधः नास्ति, अयं तु इदं तु किञ्चन विधिः, इदं तु विधानं किञ्चन वर्तते इत्यर्थः। कथयति व्याख्याता, अभ्रूपुंसादीनाम् इति वक्तव्यम् इति वार्तिके। अ इति लुप्तप्रथमाकं पृथक्पदम् इति, नाम तत्र भवन्तः निषेधं नावगच्छन्तु इति केचन तथा विग्रहं प्रदर्शयन्ति। नाम एवं रीत्या व्याख्यानं तत्र कुर्वन्ति, अथवा एवं रीत्या व्याख्यान्तरं तत्र भवितुम् अर्हति। वस्तुतः मूले इदं नोक्तं यत् केचन इति कथयन्ति। मूले तु अयमेव विचारः आरब्धः वर्तते यत् इति एवं रीत्यापि अस्य अन्यत् व्याख्यानं भवितुम् अर्हति। अन्यविधं व्याख्यानं कृत्वा इष्टस्य प्रयोगस्य अत्र प्राप्तिः भवितुम् अर्हति इत्यर्थः। एवं तर्हि तत्र अभ्रू इत्यत्र अ इति पृथक् कर्तव्यम्, अपि च भ्रूकुंसादीनाम् इति वक्तव्यम् इति पृथक् कर्तव्यं। तर्हि तत्र अ इति पृथक् पदम् एकं भवति, अकारान्तम् एव। तच्च लुप्तप्रथमाकं भवति, उक्तं खलु व्याख्यात्रा। इति वार्तिके अ इति लुप्तप्रथमाकं पृथक् पदं, नाम अ इति पृथगेव पदम् अत्र भवति इत्यर्थः। एवं खलु। अग्रे कथयति, तथा च भ्रूकुंसादीनाम् अवयवः यः भ्रूशब्दः, नाम यदि एवं रीत्या वार्तिकस्य पदच्छेदः क्रियते, कथम् अह भ्रूकुंसादीनाम् इति वक्तव्यं, तर्हि कः अर्थः वार्तिकस्य भवति सम्पन्नः तद्विषये कथयति। तथा च भ्रूकुंसादीनाम् अवयवः यः भ्रूशब्दः, तस्य अकारः अन्तादेशः स्यात् इति व्याख्यान्तरम् इत्यर्थः। नाम भ्रूशब्दस्य यः उ इति वर्णः वर्तते तस्य अ इति आदेशः भवति इति अन्यत् व्याख्यानं भविष्यति यदि पदच्छेदः एवम् अस्माभिः करिष्यते। भ्रूकुंसादीनां तत्र अ इति पदं तत्र अकारान्तं व्यपदेशीवद्भावेन अकारान्तं स्वीक्रियेत यदि लुप्तप्रथमाकं, तर्हि प्रयोगः कथम् अग्रे पश्यन्तु। भ्रुवः कुंसः भाषणं शोभा वा। अधुना कुंसशब्दस्य अर्थं कथयन्नस्ति। भ्रुवः कुंसः, कुंसः इत्यस्य अर्थः कः? भाषणम् अथवा शोभा। नाम एतेषां सर्वेषां समानाः एव अर्थाः वर्तन्ते। तत्र शोभा वा यस्य सः स्त्रीवेषधारी नर्तकः। भ्रुवः इति न उक्तं, किमुक्तं? भ्रुवा इत्युक्तं खलु। भ्रुवा कुंसः भाषणं शोभा वा यस्य
सः स्त्रीवेषधारी नर्तकः इत्युच्यते खलु। अग्रे कथयति भ्रुवः कुटिः कौटिल्यं इति तु अग्रिमा पङ्क्तिः। मया उदाहरणं त्यक्तम्। अस्तु, उदाहरणं पश्यन्तु आदौ। भ्रकुंसः भ्रकुटिः इति अस्ति खलु उदाहरणं, तत्साधनीयम्। अग्रे कुंसादीनाम् अर्थः अग्रिमायां पङ्क्तौ उच्यमानः अस्ति। अस्तु अस्तु, तर्हि किमुक्तं पूर्वम्? अकारः अनेन विधीयते इति व्याख्यान्तरं। ततः कः प्रयोगः? भ्रकुंसः भ्रकुटिः। विग्रहादिकं सर्वं पूर्ववदेव। भ्रूशब्दस्य स्थाने एतेन वार्तिकेन, नाम व्याख्यानं यद्भिन्नं व्याख्यानम् अत्र स्वीकृतं वर्तते, भिन्नं व्याख्यानं पुरस्कृत्य तत्र भ्रू इत्यस्य शब्दस्य स्थाने अ इति आदेशः। तस्मिन्नपि यः ऊकारः वर्तते तस्य स्थाने अ इति आदेशः, अन्त्यस्य अलः आदेशः। अतः भ्रू इत्यस्य ऊकारस्य अ इति जातः, तर्हि भ्रकुंसः इति प्रयोगः सिद्ध्यति। एवमेव भ्रकुटिः इति प्रयोगः सिद्ध्यति। अतः एते अपि प्रयोगाः श्रूयन्ते। अस्तु, श्रूयन्ते यदि, तर्हि अस्माकं सविधे किम्? अभ्रूपुंसादीनाम् इति वक्तव्यम् इत्यस्य प्रकारद्वयेन व्याख्यानं कर्तव्यं। प्रकारद्वयेन व्याख्यानं कृत्वा भ्रकुंसः भ्रकुटिः इत्यादयः प्रयोगाः अपि लप्स्यन्ते इति। एवं किल। इदानीम् अग्रे कथयन् अस्ति। ध्रुवः कुंसः भाषणं शोभा वा यस्य सः स्त्रीवेषधारी नर्तकः इति एवमपि वक्तुं शक्यते। अथवा बहुव्रीहिद्वारा अस्माभिः विग्रहः कृतः, बहुव्रीहिद्वारा एव विग्रहः कर्तव्यः इति नास्ति। तत्पुरुषादिभिरपि विग्रहः भवितुम् अर्हति। भ्रुवः कुंसः इति नाम भ्रुवः कुंसः नाम शोभा इत्यपि वक्तुं शक्नुमः। अपि च भ्रुवः कुटिः इति षष्ठीतत्पुरुषतया अपि वक्तुं शक्यते। बहुव्रीहिस्तु कर्तुं शक्यते एव, तत्र तु संशयः नास्ति। परन्तु तं बहुव्रीहिस्थं विग्रहम् आदाय एव तत्र अर्थबोधं कारयन् अस्ति व्याख्याता। तेन षष्ठी तत्पुरुषतया विग्रहो न भवितुम् अर्हति इति तु नास्ति। यतः तस्य निषेधस्तु न उच्यमानः अस्ति। निषेधस्तु न उच्यमानः वर्तते। अतः भवतु। किं कथयति? भ्रुवः कुंसः भाषणं शोभा वा यस्य सः स्त्रीवेषधारी नर्तकः। अस्तु, नाम नर्तकाः भवन्ति खलु केचन पुरुषाः अपि स्त्रियः वेषं धृत्वा स्त्रीवत् नृत्यं कुर्वन्ति। तर्हि तस्य भ्रुवः भाषणं नाम साक्षात् भ्रूः भाषितुं न शक्यते, परन्तु लाक्षणिकः प्रयोगः एषः। नाम भ्रुवा एव सर्वं कथयति इति। भ्रुवि तथा भङ्गिमानम् उत्पाद्य सर्वं कथयति इति। अथवा तस्य भ्रुवः शोभा वा इति वा तत्र कुंसशब्दस्य अर्थम् आदाय अस्माभिः विग्रहः द्रष्टव्यः भवति। अपि च सर्वाणि रूपाणि अत्र ज्ञातव्यानि भवन्ति, तेषाम् अर्थश्च बुद्धौ स्थापनीयः भवति। अग्रे किं कथितवान्? भ्रुवः कुटिः कौटिल्यं। कुटिर्नाम कौटिल्यं, कुटिलतायाः भावः कौटिल्यम् इति, अथवा कुटिलस्य भावः कौटिल्यम् इत्युच्यते। किं कथयति व्याख्याता? किं भ्रुवः कुंसो भाषणमिति तदर्थज्ञापनम् इत्यर्थः। नाम कुंसः इत्यस्य तत्र अर्थस्य ज्ञापनं क्रियमाणं वर्तते इत्यर्थः। क्व मूले भ्रुवः कुंसः भाषणं शोभा इति कुंसशब्दस्य अर्थाः अपि च आहत्य उदाहरणस्य विग्रहादिकमपि ज्ञाप्यमानं वर्तते केन? ग्रन्थकारेण इत्यर्थः। अग्रे कथयति भ्रकुंसश्च भ्रुकुंसश्च भ्रूकुंसश्चेति नर्तकः इत्यमरः। ओह, एवं रीत्या नर्तकार्थे एव उपयुज्यते इति। तर्हि तु यत्र भ्रकुंसः इत्यत्र व्याख्यान्तरमादाय अस्माभिः भ्रू इत्यस्य ऊकारस्य अ इति आदेशः कृतः। एवं किल?
भ्रुकुंसः इति तु वार्तिकस्य नाम इयङ् वङ् इति निषेधस्य निषेधद्वारा ह्रस्वविधानं भवति, विकल्पेन भवति। अतः प्रयोगद्वयं तत्र लब्धं, भ्रुकुंसः अपि च भ्रूकुंसश्चेति नर्तकः। तर्हि तु अत्र बहुव्रीहिः एव ग्राह्यः, समीचीनं। यत् मूले उक्तं, परन्तु केन, कदा, यदा भ्रूशब्दात् पुंसशब्दः परतः भवति तदा तु नर्तकः एव ग्राह्यः कश्चन। अतः कोशवाक्यमादाय विग्रहं कृतवान् मूले, किं भ्रुवा कुंसः भाषणं शोभा वा यस्य सः स्त्रीवेषधारी नर्तकः। नाम कश्चन स्त्रीवेषधारी नर्तकः, तस्य कृते एव एते प्रयोगाः उपयुज्यन्ते। के? भ्रुकुंसः, भ्रकुंसः अथवा ह्रस्व उकारयुक्तः भ्रुकुंसः अथवा दीर्घ उकारयुक्तः भ्रूकुंसः इति। समीचीनं। सः नर्तकविशेषः एव कश्चन, यत्र भ्रूशब्दात् परतः कुंसशब्दः श्रूयमाणः वर्तते। अतः कुटिशब्दपक्षे तु तत्र व्याख्यान्तरमपि भवितुम् अर्हति। नाम तत्र षष्ठी तत्पुरुषोऽपि गृहीतुं शक्यते। यत् कुटिशब्दे परतः अपि नर्तकः एव गृह्यते इति एतदर्थं कोशे व्यवहारः नास्ति। कुंसशब्दपरतः एव नर्तकार्थः ग्राह्यः इति कोशे तत्र नामानुशासनं कृतं वर्तते। नामलिङ्गानुशासनम् इति खलु अमरकोशस्य नामान्तरम्। अतः तत्र एवं रीत्या अनुशासनम् उपनिबद्धं वर्तते कोशकारेण। अतः कुंसशब्दे परतः तु नर्तकः एव ग्राह्यः। कुटिशब्दे परतः तु तत्र नर्तकात् भिन्नार्थः अपि भवितुम् अर्हति। यथा भ्रुवः कुटि, भ्रूकुटिः, भ्रकुटिः, भ्रुकुटिः इत्यादयः प्रयोगाः भवितुम् अर्हन्ति इति। अग्रे कथयति, भ्रकुटिर्भ्रुकुटिर्भ्रूकुटिः स्त्रियाम् इत्यमरः इत्यपि अमरे एव उक्तं वर्तते। भ्रकुटिः यत्र व्याख्याभेदेन अकारादेशः भवति ऊकारस्य स्थाने, तत्र च तस्य एव प्रथमम् अर्थमादाय निषेधस्य निषेधद्वारा पुनः ह्रस्वविकल्पः यदा लभ्यते तदा उदाहरणद्वयं, किं भ्रुकुटिः भ्रूकुटिः इति लभ्यते इत्यर्थः। नाम स्त्रीलिङ्गे भवति इति कोशे उच्यते इति। एवं किल। तत्र गोपालदत्तपाण्डेयादयः हिन्दीव्याख्याकाराः अपि कथयन्ति, गोविन्दाचार्यादयः, ते अत्र किं कथयन्ति नाम केचन तत्र भ्रीकुटि इति नाम ऋवर्णयुक्तमपि प्रयोगं साधयन्ति। भ्रिकुटिः, अतः सः प्रयोगः तु कैश्चित् जनैः तत्र अस्य शब्दस्य नाम ऋवर्णयुक्तस्य, नाम भकारानन्तरं ऋवर्णमपि केचन पठन्ति इति। अतः तस्य शब्दस्य तत्र भ्रुकुटिः इति भ्रुकुंसः इत्यादीनां प्रयोगानां सिद्धिं केचन तत्र पृषोदरादीनि यथोपदिष्टम् इति पृषोदरादिगणे भावत्वात् अथवा आकृतिगणत्वात् तस्य तस्मिन् गणे पाठं कृत्वा तत्र ऋवर्णम् अपि तत्र कथयन्ति इति। यद्यपि एषः विचारः अत्र दीक्षितेन नोक्तः, मूले नोक्तः वर्तते, परन्तु ते हिन्दीव्याख्यातारः तादृशं प्रयोगं क्वचित् दृष्टवन्तः स्युः। अतः पृषोदरादिगणकल्पना तैः क्रियमाणा वर्तते इति। नाम केषुचित् कोशेषु तथा प्रयोगाः दृश्यन्ते, नाम यत्र ऋवर्णः अपि दृश्यमानः वर्तते। अयुण् ऋ लुक् ऋ इति भकारानन्तरं ऋ इति वर्णः। भ्रुकुटिः इत्यपि क्वचित् दृश्यमानम् अथवा श्रूयमाणं भवति कोशेषु। तत्र पृषोदरादिगणे अस्य शब्दस्य अन्तर्भावं कृत्वा तस्य अपि साधुत्वं कथनीयं। नाम अत्र उ इत्यस्य, भ्रू इत्यस्य शब्दस्य उ इत्यस्य स्थाने ऋ इति आदेशः, अ इति आदेशस्तु अस्माभिः साधितः, परन्तु ऋ इति आदेशः
गणे पाठसामर्थ्यात् ज्ञातव्यः इति तत्र कश्चन इतोपि विचारः व्याख्यान्तरे लक्षितः मया अत्र उक्तः। यद्यपि बालमनोरमाकारेण तथा नोच्यमानं वर्तते, न च मूले एव तथा उक्तं वर्तते इत्यपि स्मर्तव्यम्। अस्तु इति एतावान् विशेषः एतत् सूत्रगतः। आहत्य इको ह्रस्वो ङोगालवस्य इत्यस्य सूत्रस्य इदं क्षेत्रं प्रवृत्तं, नाम तस्य निषेधवार्तिकं, तस्य निषेधस्य पुनः निषेधवार्तिकम् इत्यर्थः। समीचीनम्। इतः परं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं भवति एकतद्धिते च इति। एकतद्धिते च इत्यस्य तत्र पदच्छेदः द्रष्टव्यः। इदं सूत्रम् अस्माभिः गतप्रकरणे समासप्रकरणे एव सर्वनाम्नो वृत्तिमात्रे पुंवद्भावो भवति इति वार्तिकचर्चायां यदा एकत्वम् एकता इति एतेषां प्रयोगाणां व्याख्यायां यदा चर्चा कृता तदा इदं सूत्रं तत्र विशेषेण स्मृतमासीत् इति भवन्तः स्मरेयुः इति अहं भावयामि। न स्मरन्ति चेदपि मया स्मारितं। नाम अस्य सूत्रस्य पूर्वं विशिष्टम् अर्थं ज्ञातुम् अस्माभिः अथवा विशिष्टां व्यवस्थां ज्ञातुम् अस्माभिः स्मरणं कृतमासीत्। तस्य च पठनम् अधुना क्रियमाणम् अस्ति। एकतद्धिते च इति तत्र पदविभागः कर्तव्यः वर्तते। अत्र त्रीणि पदानि सन्ति। एक इति एकं पदं वर्तते। तत्र व्याख्यात्र कथयिष्यते अग्रे, कथयन्नेव अस्ति, पश्यन्तु अधः व्याख्यायाम्। एकेति लुप्तषष्ठीकं, तत्र षष्ठ्यः लुक् जातं वर्तते, षष्ठ्यन्तं तद्पदं। वस्तुतः एकस्य तद्धिते च एवं रीत्या सूत्रम् अवगन्तव्यं। परन्तु तत्र सूत्रकारेण षष्ठ्याः लुकं विधाय विभक्तिलुक् भवति खलु, कथं सुपां सुलुक् पूर्वसवर्णा छेया डाड्याया जालः इत्यादिभिः नियमैः। तर्हि एका इति तत्र लुप्तषष्ठीकं पदं, तद्धिते इति सप्तम्यन्तं पदं वर्तते, च इति तु अव्ययपदं भवति इति जानीमः वयं। तत्र इको ह्रस्वो ङोगालवस्य इत्यस्मात् गतसूत्रादेव ह्रस्वः इति अनुवर्तते। समीचीनम्। उत्तरपदे इति अधिकारस्तु वर्तते एव। सूत्रार्थः द्रष्टव्यः। व्याख्याता किं कथयन्नस्ति? एकेति लुप्तषष्ठीकं तदाह एकशब्दस्येति। मूले उक्तं खलु, किमुक्तं पश्यन्तु। एकशब्दस्य ह्रस्वः स्यात् तद्धिते उत्तरपदे च परतः। नाम तद्धिते च इत्यनेन तत्र उत्तरपदम् अपि ग्राह्यं खलु। नाम तद्धितप्रत्यये परतः उत्तरपदे च परतः एक इति शब्दस्य ह्रस्वविधानं भवति इति उदाहरणानि द्रक्ष्यन्ते। तत्र तद्धितप्रत्यये परतः अपि उदाहरणमेकमत्र सम्भवति, उत्तरपदे परतश्चापि अत्र उदाहरणमेकं सम्भवति इति। समीचीनं। तद्धित् इति प्रत्ययविशेषः कश्चन वर्तते, परतः तस्य परिगणनं क्रियमाणं वर्तते इति कृत्वा उत्तरपदाधिकारे तदन्तविधिर्नास्ति इत्यस्याः परिभाषायाः अपि प्रवृत्तिः अत्र ज्ञातव्या। यतः तद्धितद्वारा प्रत्ययाः गृह्यन्ते। अपि च अत्र एकशब्दः पूर्वत्वेन परिगण्यमानः वर्तते, नाम पूर्वपदत्वेन परिगण्यमानः वर्तते। उत्तरपदत्वेन तद्धितः इत्युच्यते, अपि च उत्तरपदम् इत्युच्यते। अतः तद्धितस्तु कश्चन प्रत्ययः, अतः तद्धितान्तम् उत्तरपदत्वेन भवति इति तु अत्र भ्रमः न कर्तव्यः।
परन्तु तद्धितप्रत्ययः एव परतः अत्र अपेक्षितः। किञ्च उत्तरपदं यत्किमपि भवितुम् अर्हन्ति तद्धितान्तभिन्नम्। अतः एषः विशेषः अत्र तत्र उत्तरपदाधिकारे तदन्तविधिर्न न भवति इति परिभाषां मनसि कृत्य अत्रापि सूत्रार्थः अवगन्तव्यः इत्यर्थः। समीचीनम्। एतावत्पर्यन्तम् अस्य अस्माभिः सूत्रार्थः एव दृष्टः। अस्य सूत्रस्य उदाहरणानि अस्माभिः अग्रिमपाठे द्रक्ष्यन्ते। यतः उदाहरणेषु सन्ति अत्र केचन विशेषाः। सद्यः पाठस्य अत्रैव उपसंहरणं क्रियते। एवञ्च समासाश्रयविधिप्रकरणस्य अष्टमः पाठः अपि समाप्तिं गच्छति। मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।